ओ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय ॐ गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्रीगुरवे नमः ॐ श्रीं ह्रीं सरस्वत्यै नमः ॐ श्रीं ह्रीं सरस्वत्यै नमः ॐ श्रीं ह्रीं सरस्वत्यै नमः अरिहियों तत्सत श्री गुरुभ्यो नमः हरि ओम एवरीवन एंड वेलकम टू अनदर सेशन ऑफ कीता योगा वेलकम टू ऑल द विनात्म ज्योतिस टुडे लेट अस लर्न 2.16 17 एंड 118 यू विल बी हियरिंग पद्मजीस वॉइस फ़ॉलोड बाय माय वॉइस प्लीज रिपीट इन म्यूट ना न असतः असतः विद्यते विद्यते भावः भावः न न अभावः अभावः विद्यते विद्यते सतः सतः उभयोः उभयोः अपि अपि दृष्टः दृष्टः अन्तः अन्तः तु तु अनायोहो अनायोहो तत्वा, तत्वा तत्वा दर्शी भीहि भी नासतो विद्यते भावो नासतो विद्यते भावो नाभावो विद्यते सतः नाभावो विद्यते सतः उभयोरपि दृष्टोन्तः उभयोरपि दृष्टोन्तः त्वनयोस्तत्त्वदर्शिभिः त्वनयोस्तत्त्वदर्शिभिः नासतो विद्यते भावो न भावो विद्यते शतह नासतो विद्यते भावो न भावो विद्यते शतह उभयो रपि दृष्टों तहा द्वानयोः उभयोरपि दृष्टः त्वनयोस्तत्त्वदर्शिभिः नासतो विद्यते भावो नाभावो विद्यते सतः उभयोरपि दृष्टन्तः त्वनयोस्तत्त्वदर्शिभिः नासतो विद्यते भावो, नाभावो विद्यते सतः उभयो रपिद्रस्टोंतह, त्वनयो स्थत्व दर्शिभिह। Of the transient, there is no endurance, and of the eternal, there is no cessation. This has verily been observed. ಯಾವುದು ಕ್ಷಣಿಕವೋ ಅದು ಶಾಶ್ವತ ಅಲ್ಲ ಮತ್ತು ಯಾವುದು ಶಾಶ್ವತವೋ ಅದಕ್ಕೆ ನಿಲುಗಡೆ ಇಲ್ಲ ಎರಡರ ಸ್ವರೂಪವನ್ನು ಗಮನಿಸಿ ಸತ್ಯದ ದಾರ್ಶನಿಕರು ಈ ತೀರ್ಮಾನಕ್ಕೆ ಬಂದಿದ್ದಾರೆ अविनाशी अविनाशिनाशि तत्व सर्वद विनाशम विनाशम अव्ययस्य अव्ययस्य अस्य अस्य न न कश्चित कश्चित कर्तुम कर्तुम अर्हति अर्हति अविनाशितु तद्विद्धि अविनाशितु तद्विद्धि येन सर्वमिदं ततम् येन सर्वमिदं ततम् यस्यास्य न कश्चित्कर्तुमर्हति न कश्चित् कर्तुमर्हति अविनाशितु तद्विद्धि येन सर्वमिदं ततम् अविनाशितु तद्विद्धि येन सर्वमिदं ततम् कश्चित् कर्तुमर्हति विनाशमव्ययस्यास्य न कश्चित् कर्तुमर्हति अविनाशितु तद्विद्धि येन सर्वमिदं ततं विनाशमव्ययस्यास्य न कश्चित्कर्तुमर्हति अविनाशितु तद्विद्धि येन सर्वमिदं ततं विनाशमव्ययस्यास्य ಇಂಪೆರಿಶಬಲ್ ಸೋಲ್ ಯಾವುದು ಇಡೀ ದೇಹವನ್ನು ವ್ಯಾಪಿಸಿದೆಯೋ ಅದನ್ನು ಅವಿನಾಶಿ ಎಂದು ತಿಳಿ ನಾಶವಾಗದ ಆತ್ಮದ ನಾಶಕ್ಕೆ ಯಾರೂ Karana raga lara ru. Anta Anta Vantaha Vantaha Ime Ime Dehaha Dehaha Nityasya Nityasya Utaha. उत्तरण अप्रमेयस्य अप्रमेयस्य अमेयर अप्रमे तस्मा युध्यस्व युध्यस्व भारत भारत अन्तवन्त इमे देहा अन्तवन्त इमे देहा नित्यस्योक्ता शरीरिणः नित्यस्योक्ता शरीरिणः अनाशिनो प्रमेयस्य अनाशिनो प्रमेयस्य तस्माद्युध्य स्वभारत तस्माद्युध्यस्वभारत अन्तवन्त इमे देहा नित्यस्योक्ताः शरीरिणः अन्तवन्त इमे देहा नित्यस्योक्ताः शरीरिणः अनाशिनो प्रमेयस्य तस्माद्युध्य स्वभारत अनाशिनो प्रमेयस्य तस्माद्युध्यस्वभारत अन्तवन्त इमे देहा नित्यस्योक्ता शरीरिणः अनाशिनो प्रमेयस्य तस्माद्युध्यस्वभारत अन्तवन्त इमे देहा नित्यस्योक्ताः शरीरिणः अनाशिनो अनाशिनोप्रमेयस्य तस्माद्युध्यस्वभारत ಓನ್ಲಿ ದ ಮೆಟೀರಿಯಲ್ ಬಾಡಿ ಇಸ್ ಪೆರಿಶೆಡಿ ಸೋಲ್ ವಿಧಿನ್ ಕೇವಲ ಭೌತಿಕ ದೇಹವು ನಾಶವಾಗುತ್ತದೆ ಒಳಗಿನ ಆತ್ಮವು ಅವಿನಾಶಿ ಅಳೆಯಲಾಗದ್ದು ಮತ್ತು ಶಾಶ್ವತವಾದದ್ದು ಆದುದರಿಂದ ओ भारतवंशस्थने असतो ओ असतोमा सद्गमया तमसोमा ज्योतिर्गमय मृत्योर्मा अमृतं गमय शान्तिः मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम् लोकाः समस्ताः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु हरि ॐ तत्सत् सर्वं श्री कृष्णार्पणमस्तु हरि ओम एवरीवन थैंक यू फॉर जॉइनिंग टुडे थैंक यू ऑल हरि ओम